नमस्यामो मित्राणि। सिद्धान्तकौमुद्याः भवादिप्रकरण पाठे भवतां समेषां स्वागतम् अस्ति। 1सप्ततिः पाठाः सम्पन्नाः। अद्य 2सप्ततितमः पाठः आरभ्यते। तत्र विगते पाठे सेक्री श्रेक्री स्रकी श्रकी श्लकी गतौ एतेषां धातूनां प्रतिलकारम् एकैकं रूपम् उक्तम्। ततः अग्रे अद्य अन्येषां धातूनां रूपाणि उच्यन्ते। तत्र धातुः वर्तते शकी शङ्कायाम्। शङ्कायाम् अर्थे शकी धातुः वर्तते। अयम् इदित् अस्ति। इदित्वात् नुमागमे नकारस्य अनुस्वारे परसवर्णे शङ्क इति धातुः जायते। शङ्कायाम् अर्थे उपरि अपि एकः धातुः गतः रेक्रि शङ्कायाम्। रेकते रेकेते रेकन्ते अयमपि तस्मिन्नेव अर्थे वर्तते। अस्य लटि रूपाणि भवन्ति शङ्कते शङ्केते शङ्कन्ते शङ्कसे शङ्केते शङ्कत्वे शङ्के शङ्कावहे शङ्कामहे। अस्य धातोः अर्थस्तु वैयाकरणानां विशेषरूपेण प्रियः। यतोहि वैयाकरणाः पदे पदे शङ्कन्ते, प्रतिसूत्रं शङ्काः भवन्ति, तत्रापि प्रतिपदं शङ्काः भवन्ति। एतत् किमर्थम्, इदं किमर्थं पठन्ति एव भवन्तः। स्थाने स्थाने शङ्काः आगच्छन्ति। भवतां मनसि अपि शङ्काः उत्थिताः भवन्ति। तासां समाधानम् अपि क्रियते। शङ्कायाः उत्थानं सूचकः भवति यत् पिपठिषुः विषयम् अवगाहते। विषयावगाहनं जायमानम् अस्ति इत्यर्थस्य सूचनं भवति शङ्का। यः विषयं न अवगच्छति सः कथं शङ्किष्यते। यः किमपि जानाति किमपि न जानाति तस्य मनसि शङ्का उत्थिता भवतु नाम। अस्य धातोः प्रयोगः प्राचुर्येण दृश्यते। वैयाकरणाः तु शङ्कन्ते एव। अन्येषु अपि शास्त्रेषु शङ्कासमाधानानि भवन्ति। तद्रीत्यैव शास्त्रार्थस्य अवगमनं भवति। कविभिः अपि प्रयोगः कृतः। स्मरन्ति भवन्तः अभिज्ञानशाकुन्तलस्य तत् श्लोकं। दुष्यन्तः कथयति भाव हृदय साभिलाषः। साभिलाषं भाव हृदय साभिलाषं सम्प्रति संदेह निर्णयो जातः। भव हृदय साभिलाषं सम्प्रति संदेह निर्णयो जातः। आशंकसे यदग्निं तदिदं स्पर्शक्षमं रत्नम्। शकुन्तलाम् अधिकृत्य आशंकसे इति प्रयोगः। आङ् पूर्वकः शङ्कसे लटि मध्यम पुरुषैकवचने तत्र आङ् योगे आशंकसे। आशंकां करोषि भवतु। अग्रे अन्येषु लकारेषु रूपाणि वक्तव्यानि। लिटि
शशंके शशंकाते शशंकिरे शशंकिषे शशंकाते शशंकिद्वे शशंके शशंकिवहे शशंकिमहे। लुटी शंकिता शंकितारौ शंकितारा शंकितासे शंकितासाते शंकिताद्वे शंकिताहे शंकितास्वहे शंकितास्महे। लिटि शंकिष्यते शंकिष्येते शंकिष्यन्ते शंकिष्यसे शंकिष्येते शंकिष्यद्वे शंकिष्ये शंकिष्यावहे शंकिष्यामहे। लोटि शंकताम शंकेताम शंकन्ताम शंकस्व संकेताम शंकद्वम शंकै शंकावहै शंकामहै। लङि अशंकत अशंकेताम अशंकन्त अशंकथाः अशंकेताम अशंकद्वम अशंके अशंकावहि अशंकामहि। विधिलिङि शंकेत शंकेयाताम शंकेरन् शंकेथाः शंकेयाताम शंकेद्वम शंकेय शंकेवहि शंकेमहि। आशीर्लिङि शंकिशीष्ट शंकिशीयास्ताम शंकिशीरन् शंकिशीष्ठाः शंकिशीयास्ताम शंकिशीद्वम शंकिशीय शंकिशीवहि शंकिशीमहि। लुङि अशंकिष्ट अशंकिशाताम अशंकिशत अशंकिष्ठाः अशंकिशाताम अशंकिड्वम अशंकिद्वम अशंकिषि अशंकिष्वहि अशंकिष्महि। लिङि अशंकिष्यत अशंकिष्येताम असंकिष्यन्त असंकिष्यथा असंकिष्येताम असंकिष्यद्वम असंकिष्ये असंकिष्यामहि असंकिष्यामहि। अग्रे धातु वर्तते अकि लक्षणे इदित्वात् नुमागमे अंक धातु भवति। लक्षणं चिह्नीकरणं चिह्नांकनम्। लटि अंकते अंकेते अंकन्ते अंकसे अंकेते अंकद्वे अंके अंकावहे अंकामहे। लिटि द्वित्वे कृते अभ्यास लोपे अभ्यासे अकारस्य अत आदेः इति दीर्घः ततः परस्य द्विहलः धातोः अंक इत्यस्य नुडागम तस्मान्वट् द्विहलः इति सूत्रेण। नुडागमे आ न अंक सम्मेलने आनंक तत्र प्रत्ययोगे रूपाणि सिद्ध्यन्ति। आनंके आनंकाते आनंकिरे आनंकिषे आनंकाते आनंकिद्वे आनंके आनंकिवहे आनंकिमहे। लुटि अंकिता अंकितारौ अंकितारः अंकितासे अंकितासाते अंकिताद्वे अंकिताहे अंकितास्वहे अंकितास्महे। लिटि अंकिष्यते अंकिष्येते अंकिष्यन्ते अंकिष्यसे अंकिष्येते अंकिष्यद्वे अंकिष्ये अंकिष्यावहे अंकिष्यामहे। लोटि अंकताम अंकेताम अंकन्ताम अंकस्व अंकेताम अंकद्वम अंकै अंकावहै अंकामहै। लङि आंकत आंकेताम आंकन्त आंकथाः आंकेताम आंकद्वम आंके आंकावहि आंकामहि। विधिलिङि अंकेत अंकेयाताम अंकेरन् अंकेथाः अंकेयाताम अंकेद्वम अंकेय अंकेवहि अंकेमहि। आशीर्लिङि अंकिशिष्ट अंकिशीयास्ताम अंकिशीरन् अंकिशिष्ठाः अंकिशीयास्ताम अंकिशीद्वम अंकिशीय अंकिशीवहि अंकिशीमहि। लुङि आंकिष्ट आंकिशाताम आंकिशत आंकिष्ठाः आंकिशाताम आंकिद्वम आंकिद्वम आंकिषि आंकिष्वहि आंकिष्महि। लिङि आंकिष्यत आंकिष्येताम आंकिष्यन्त आंकिष्यथाः आंकिष्येताम आंकिष्यद्वम आंकिष्ये आंकिष्यावहि आंकिष्यामहि। वकी कौटिल्ये कौटिल्यम कुटिलताचरणम
तत्र वकि धातु वर्तते इति त्वात्नुमागमे वंक इति धातु रूपम जायते तस्य लटि वंकते वंकेते वंकन्ते वंकसे वंकेते वंकद्वे वंके वंकावहे वंकामहे लिटि ववंके ववंकाते ववंकिरे ववंकिषे ववंकाते ववंकिद्वे ववंके ववंकिवहे ववंकिमहे लुटी वंकिता वंकितारौ वंकितारा वंकितासे वंकितासाते वंकिताद्वे वंकिताहे वंकितास्महे वंकितास्महे लिटि वंकिष्यते वंकिष्येते वंकिष्यन्ते वंकिष्यसे वंकिष्येते वंकिष्यद्वे वंकिष्ये वंकिष्यावहे वंकिष्यामहे लोटी वंकताम वंकेताम वंकन्ताम वंकस्व वंकेताम वंकध्वम वंकै वंकावहै वंकामहै लङि अवंकत अवंकेताम अवंकन्त अवंकथा अवंकेताम अवंकध्वम अवंके अवंकावहि अवंकामहि विधिलिंगि वंकेत वंकेयाताम वंकेरन् वंकेथा वंकेयाताम वंकेध्वम वंकेय वंकेवहि वंकेमहि आशीर्लिंगि वंकिशिष्ट वंकिशीयास्ताम वंकिशीरन् वंकिशिष्ठा वंकिशीयास्ताम वंकिशीध्वम वंकिशीय वंकिशीवहि वंकिशीमहि लुङि अवंकिष्ट अवंकिशाताम अवंकिशत अवंकिष्ठा अवंकिशाताम अवंकिध्वम अवंकिध्वम अवंकिषे अवंकिष्वहि अवंकिष्महि लृङि अवंकिष्यत अवंकिष्येताम अवंकिष्यन्त अवंकिष्यथा अवंकिष्येताम अवंकिष्यध्वम अवंकिष्ये अवंकिष्यावहि अवंकिष्यामहि अग्रे मकी मंडने मंडनम भूषणम भूषायाम इति त्वात्नुमि मंक धातु भवति मंक धातोः रूपाणि मंकते मंकेते मंकन्ते मंकसे मंकेते मंकद्वे मंके मंकावहे मंकामहे लिटि ममंके ममंकाते ममंकिरे ममंकिषे ममंकाते ममंकिद्वे ममंके ममंकिवहे ममंकिमहे लुटि मंकिता मंकितारौ मंकितारा मंकितासे मंकितासाते मंकिताद्वे मंकिताहे मंकितास्महे मंकितास्महे लिटि मंकिष्यते मंकिष्येते मंकिष्यन्ते मंकिष्यसे मंकिष्येते मंकिष्यद्वे मंकिष्ये मंकिष्यावहे मंकिष्यामहे लोटी मंकताम मंकेताम मंकन्ताम मंकस्व मंकेताम मंकध्वम मंकै मंकावहै मंकामहै लिटि अमंकत अमंकेताम अमंकन्त अमंकथा अमंकेताम अमंकध्वम अमंके अमंकावहि अमंकामहि लंगी लंगी जाता नहीं विधिलिंगी मंकेत मंकेयाताम मंकेरन् मंकेथा मंकेयाताम मंकेध्वम मंकेय मंकेवहि मंकेमहि आशीर्लिंगी मंकिशिष्ट मंकिशीयास्ताम मंकिशीरन् मंकिशिष्ठा मंकिशीयास्ताम मंकिशीध्वम मंकिशीय मंकिशीवहि मंकिशीमहि लुङि अमंकिष्ट अमंकिशाताम अमंकिशत अमंकिष्ठा अमंकिशाताम अमंकिध्वम अमंकिध्वम अमंकिषे अमंकिष्वहि अमंकिष्महि लृङि अमंकिष्यत अमंकिष्येताम अमंकिष्यन्त अमंकिष्यथा अमंकिष्येताम अमंकिष्यध्वम अमंकिष्ये अमंकिष्यावहि अमंकिष्यामहि अग्रे वर्तते कक धातुः लौल्ये लौल्यम इत्यस्य अर्थद्वयं गर्वश्चापल्यं च गर्वः अभिमानकरणं चापल्यं चञ्चली भावः चाञ्चल्यं तत्र वर्तते अयं धातुः लटि ककते ककेते ककन्ते ककसे ककेते ककद्वे कके ककावहे ककामहे लिटि अस्य एत्वाभ्यास लोपौ न भवतः यतोहि लिण् निमित्तकम् आदेशादिकं लिण् निमित्तादेशादिकं भवति अङ्गस्य अतः कुहोश्चुः इत्यनेन ककारस्य चुत्वं चकारः अभ्यासस्य भवति अभ्यासः भवति लिटि द्वित्वे कृते
अतः लिट् निमित्तं वर्तते आदेशे। तस्मात् कारणात् हेत्वाभ्यास लोपाभावे रूपाणि भवन्ति। लिटि चकके चककाते चककिरे चककिषे चककाते चककिद्वे चकके चचकिवहे चचकिमहे। लुटि ककिता ककितारौ ककितारः ककितासे ककितासाते ककिताद्वे ककिताहे ककितास्महे ककितास्महे। लिटि ककिष्यते ककिष्येते ककिष्यन्ते ककिष्यसे ककिष्येते ककिष्यद्वे ककिष्ये ककिष्यावहे ककिष्यामहे। लोटि ककतां ककेतां ककन्तां ककस्व ककेतां ककध्वं ककै ककावहै ककामहै। लङि अककत अककेताम् अककन्त अककथा अककेताम् अककध्वं अकके अककावहि अककामहि। विधिलिङि ककेत ककेयातां ककेरन् ककेथा ककेयाथां ककेध्वं ककेय ककेवहि ककेमहि। आशीर्लिङि ककिशिष्ट ककिशीयास्तां ककिशीरन् ककिशिष्ठा ककिशीयास्तां ककिशीध्वं ककिशीय ककिशीवहि ककिशीमहि। लुङि अककिष्ट अककिशातां अककिशत अककिष्ठा अककिशातां अककिध्वं अककिध्वं अककिशि अककिष्महि अककिष्महि। लिङि अककिष्यत अककिष्येताम् अककिष्यन्त अककिष्यथा अककिष्येताम् अककिष्यध्वम् अककिष्ये अककिष्यावहि अककिष्यामहि। अग्रे कः धातुः कुक ब्रिक आदाने आदानं ग्रहणं स्वीकरणं तत्र अर्थे एतौ धातुस्तः। कुक धातुः लघुपदः लघुपदत्वात् उपधागुणो भवति शपि परे। तर्हि लटि रूपाणि भवन्ति कोकते कोकेते कोकन्ते कोकसे कोकेते कोकद्वे कोके कोकावहे कोकामहे। लिटि कुक इत्यस्य द्वित्वे अभ्यासे हलादिशेषे कु कुक इति शिष्यते। तत्र अभ्यासे ककारस्य चुत्वे चकारो भवति। चकारस्य अभ्यासे चर्च इति चर्त्वे चकार एव। तर्हि रूपाणि भवन्ति लिटि चुकुके चुकुकाते चुकुकिरे चुकुकिषे चुकुकाते चुकुकिद्वे चुकुके चुकुकिवहे चुकुकिमहे। लोटि कोकिता कोकितारौ कोकितारः कोकितासे कोकितासाते कोकिताद्वे कोकिताहे कोकितास्महे कोकितास्महे। लिटि कोकिष्यते कोकिष्येते कोकिष्यन्ते कोकिष्यसे कोकिष्येते कोकिष्यद्वे कोकिष्ये कोकिष्यावहे कोकिष्यामहे। लोटि कोकतां कोकेतां कोकन्तां कोकस्व कोकेतां कोकध्वं कोकै कोकावहै कोकामहै। लङि अकोकत अकोकेताम् अकोकन्त अकोकथाः अकोकेताम् अकोकध्वं अकोके अकोकावहि अकोकामहि। विधिलिङि कोकेत कोकेयातां कोकेरन् कोकेथा कोकेयातां कोकेध्वं कोकेय कोकेवहि कोकेमहि। आशीर्लिङि कोकिशिष्ट कोकिशीयास्तां कोकिशीरन् कोकिशिष्ठा कोकिशीयास्तां कोकिशीध्वं कोकिशीय कोकिशीवहि कोकिशीमहि। लुङि अकोकिष्ट अकोकिशाताम् अकोकिशत अकोकिष्ठाः अकोकिशाथाम् अकोकिध्वम् अकोकिध्वम् अकोकिशी अकोकिष्वहि अकोकिष्महि। लिङि अकोकिष्यत अकोकिष्येताम् अकोकिष्यन्त अकोकिष्यथा अकोकिष्येताम् अकोकिष्यध्वम् अकोकिष्ये अकोकिष्यावहि अकोकिष्यामहि। ब्रिक धातोः रूपाणि अयमपि लघुपदः लघुपदत्वात् उपधा गुणो भवति।
उपधायां ऋडिकारः वर्तते, ऋडिकारस्य गुणे रप्रत्वे अर इति आदेशो भवति। तर्हि ब्रिक इत्यस्य लटि रूपाणि भवन्ति वर्कते, वर्केते, वर्कन्ते, वर्कसे, वर्केते, वर्कद्वे, वर्के, वर्कावहे, वर्कामहे। लिटि ब्रिक धातु हो लिटि लिटः स्थाने प्रथम पुरुष एक वचने तादेशे तस्य स्थाने एषादेशे ब्रिक ए इत्यत्र। ए इत्यस्य कित्वमपि प्राप्तम् असंयोगात् लिट् कित् ब्रिक धातुः संयोगरहितः वर्तते, तस्मात् परः अपित् लिट् वर्तते, तादेशः एष तस्य कित्वं प्राप्तम्। उगन्त लघु पदस्य च इति गुणः अपि प्राप्तः। आर् धातुके एषि प्रत्यये परतः लघु पदस्य ब्रिक इत्यस्य अंगस्य गुणः अपि प्राप्तः। तत्र कः स्यात्? गुणो वा स्यात्, प्रत्ययस्य कित्वं वा स्यात्। किम् विचार्यताम्? असंयोगात् लिट् कित् इति कित्वं स्यात् अथवा पुगन्त लघु पदस्य च इति गुणः स्यात्। कः स्यात्? विप्रतिषेधे परं कार्यं, तुल्यबल विरोधे परं कार्यं स्यात्। किमस्ति परम्? अनयोः परं किमस्ति? असंयोगात् लिट् कित् पुगन्त लघु पदस्य च अनयोः परशास्त्रं किमस्ति? पुगन्त लघु पदस्य इदं तु साप्तमिकम्। असंयोगात् लिट् कित् इति तु प्राथमिकम् एव। परत्वात् किं प्राप्तं? गुणः प्राप्तः। तर्हि किं प्रथमं गुणः कर्तव्यः? गुणः कर्तव्यः प्रथमं? गुणः न क्रियते। कथं न क्रियते? यदि उच्येत परम अपि गुणं बाधित्वा नित्यत्वात् कित्वेन भवितव्यं। कित्वं नित्यं यतो हि गुणे अकृते अपि भवति, गुणे कृते अपि भविष्यति। अतः नित्यत्वात् गुणं बाधित्वा कित्वं भविष्यति। तथा वक्तुं शक्यं किम्? वक्तुं शक्यते? नहीं। गुणात् प्राप्तु कित्वं भवितुम् अर्हति, किन्तु गुणानन्तरं कथं भवितुम् अर्हति? गुणे कृते ऋडिकारस्य रपरे अर इति गुणो भवति। तर्हि गुणे कृते किं रूपं जायते? वर्क इति। तदानीं तु अयं धातुः संयोगवान् भवति। रेफककारयोः संयोगः जायेत। तस्मात् परत्वात् कित्वं न स्यात्। असंयोगात् परः अपि लिट् कित् भवति। अतः कित्वं नित्यं नास्ति, अनित्यमेव अस्ति। अतः परत्वात् कित्वं बाधित्वा गुणेन भवितव्यम् इति प्रश्नः अत्र उपस्थितः, शङ्का उपस्थिता। इदानीमेव चर्चा क्रियमाणा आसीत्, पदे पदे शङ्का भवति, शङ्का आगता। किं स्यात्? परत्वात् कित्वं बाधित्वा गुणः स्यात्, किन्तु गुणः नेष्यते। तर्हि किं कर्तव्यं? वार्तिकता कृतं वार्तिकं, तत् वार्तिकम् अत्र उद्ध्रियते। किमस्ति वार्तिकम्? ऋडिदुपधेभ्यो लिटः कित्वं गुणात् पूर्व प्रतिषेधेन, पूर्व विप्रतिषेधेन। अत्र पर विप्रतिषेधो न प्रवर्तते, अपितु पूर्व विप्रतिषेधे एव।
विप्रतिषेधे परम कार्यम इत्यत्र परशब्दस्य इष्टवाचित्वात् यत्र यद इष्टम तत् कर्तव्यम कुत्र किम इष्टम इति शास्त्रकारैः उच्यते। अत्र परत्वात् गुणो न भवति अपितु पूर्व विप्रतिषेधेन पूर्वस्य इष्टत्वात् कित्वम् एव भवति। कुत्र अयं नियमः प्रवर्तते ऋडिदुपधेभ्यो धातुभ्यः ये धातवः ऋडिदुपधाः सन्ति तत्रैव अयं प्रश्नः जायते गुणानन्तरं संयोग संयोग संयोगस्य सत्वे कित्वं न प्राप्नोति गुणात् प्राक् प्राप्नोति असंयोगात् परत्वात्। अतः तत्रैव अयं प्रश्नः जायते कित्वं वा स्यात् गुणो वा स्यात् परत्वात् गुणेन भवितव्यम् इति। तत्र ये धातवः ऋडिदुपधाः सन्ति तेभ्यः धातुभ्यः परस्य लिटः कित्वं भवति पूर्व विप्रतिषेधेन गुणं बाधित्वा। परम अपि गुणं बाधित्वा पूर्व विप्रतिषेधेन कित्वमेव भवति न तु परत्वात् कित्वं बाधित्वा गुणो भवति। अनेन वार्तिकेन उच्यते ऋडिदुपधेभ्यो धातुभ्यः परस्य लिटः लिडादेशस्य तादेः कित्वम् एव भवति गुणात् गुणापेक्षया गुणं बाधित्वा कथं भवति तत्पूर्व विप्रतिषेधेन। अतएव ब्रिक ए इति स्थितौ परम अपि गुणं बाधित्वा अनेन वार्तिकेन पूर्व विप्रतिषेधेन कित्वमेव भवति। एष प्रत्ययस्य कित्वे कृते अनन्तरं प्राप्तस्य गुणस्य किङिति च इति निषेधो भवति। ब्रिक इत्यस्य द्वित्वे ब्रिक ब्रिक अभ्यासे ब्रिकारस्य किं भवति उरति इति अत्वे अभ्यासि स्यात् स्यात् रप्रत्वे वर्क इति रूपं भवति अलादिशेषे व इति अवशिष्यते अभ्यासे व उत्तरखण्डे ब्रिक वर्तते व ब्रिक अग्रे प्रत्ययः ए वर्तते सम्मेलने व ब्रिके एवं च व ब्रिक इति रूपे प्रत्यय योजनायां रूपाणि सिद्ध्यन्ति। व ब्रिके व ब्रिकाते व ब्रिकिरे व ब्रिकिषे व ब्रिकाते व ब्रिकिद्वे व ब्रिके व ब्रिकिवहे व ब्रिकिमहे। लुटि वर्किता वर्कितारौ वर्कितारः वर्किताशे वर्किताशाते वर्किताद्वे वर्किताहे वर्कितास्महे वर्कितास्महे। नृटि वर्किष्यते वर्किष्येते वर्किष्यन्ते वर्किष्यसे वर्किष्येते वर्किष्यद्वे वर्किष्ये वर्किष्यावहे वर्किष्यामहे। लोटि वर्कतां वर्केतां वर्कन्तां वर्कस्व वर्केतां वर्कध्वं वर्कै वर्कावहै वर्कामहै। लङि अवर्कत अवर्केतां अवर्कन्त अवर्कथाः अवर्केतां अवर्कध्वं अवर्के अवर्कावहि अवर्कामहि। विधिलिङि वर्केत वर्केयातां वर्केरन् वर्केथाः वर्केयातां वर्केध्वं वर्केय वर्केवहि वर्केमहि। आशीर्लिङि वर्किशिष्ट वर्किशीयास्तां वर्किशीरन् वर्किशिष्ठाः वर्किशीयास्तां वर्किशीत्वं वर्किशीय वर्किशीवहि वर्किशीमहि। लुङि अवर्किष्ट अवर्किशाताम् अवर्किशत अवर्किष्ठाः अवर्किशाताम् अवर्किध्वम् अवर्किध्वम् अवर्किषि अवर्किष्वहि अवर्किष्महि। लृङि अवर्किष्यत अवर्किष्येताम् अवर्किष्यन्त अवर्किष्यथा अवर्किष्येताम् अवर्किष्यध्वम् अवर्किष्ये अवर्किष्यावहि अवर्किष्यामहि। अत्र पाठविरामो विधेयः भवति। ओम शांति शांति शांति।